नमो नमः। केंद्रीय संस्कृत विश्वविद्यालयः तस्य एतत् अनौपचारिक संस्कृत शिक्षण केंद्रम्। एतस्य संस्कृत भाषा प्रमाणपत्र पाठ्यक्रमवर्गः। अत्र भवतां सर्वेषां हार्दं स्वागतम्। गतवर्गे वयं द्वितीया विभक्तिं पठितवन्तः। द्वितीया विभक्त्याः सर्वनाम शब्दानाम् एकवचनं, द्विवचनं, बहुवचनं। स्मरन्ति सर्वे? एषः हस्तः, एषः हस्तः, अहम् एषः हस्तः पश्यामि। वाक्यं शुद्धं कुर्वन्तु। कः करोति? एकं नाम वदतु। हस्तं पश्यामि। अहम् एतं हस्तं पश्यामि। सुन्दरम्। एषः हस्तः, अहम् एषः हस्तः पश्यामि। वाक्यं शुद्धम्। अहम् एतं हस्तं पश्यामि। अहम् एतं हस्तं न पश्यामि। एतं हस्तं पश्यामि, एतं हस्तं न पश्यामि। अहम् एतं हस्तं पश्यामि, एतं हस्तं न पश्यामि। एतं हस्तं। अहम् एषः करदीपः स्वीकरोमि। शुद्धं वाक्यं करोतु। अहम् एतं करदीपं स्वीकरोमि। अहम् एतं करदीपं स्वीकरोमि। अहं, भवान् एषः करदीपः स्वीकरोति। भवान् एतं करदीपं स्वीकरोति। पुनः एकवारं। एकः वदतु। भवान् तं करदीपं स्वीकरोति। एषः, भवान् एतं करदीपं स्वीकरोति। भवान् सः करदीपः स्वीकरोति। भवान् तं करदीपं स्वीकरोति। अहं त्वं सः दर्पणः पश्यसि। त्वं दर्पणं पश्यसि। दर्शयति। नेहा महोदया वदतु। नेहा छाया। त्वं तं करदीपं नेहा, अहं वदामि। नेहा महोदया पुनः वदतु एकवारं। त्वं तं दर्पणं स्वीकरोसि। सुन्दर। कोकिला महोदया। त्वं तं दर्पणं पश्यसि। त्वं, सम्यक्। त्वं तं दर्पणं पश्यसि। सुन्दरं। त्वं पश्यसि, त्वं दर्पणं पश्यसि, त्वं एतं दर्पणं पश्यसि, त्वं तं दर्पणं पश्यसि। एतं तं। सुन्दरम्। शिक्षकः वदति, शिक्षकः छात्रं वदति। छात्रम्। अहं, शिक्षकः छात्रं वदति। अहं त्वां पश्यामि। अहं त्वां पश्यामि। त्वं मां पश्यसि। त्वं मां पश्यसि। अहं
त्वां पश्यामि त्वं मां पश्यसि। अर्जुनः श्रीकृष्णः अर्जुनः श्रीकृष्णं वदति। अर्जुनः श्रीकृष्णं वदति। त्वं माम् उपदिशसि। त्वं माम् उपदिशसि किन्तु मम बुद्धिः कार्यं न करोति। त्वं माम् उपदिशसि। त्वं अहम् उपदिशसि न, अहमम् उपदिशसि न, त्वं माम् उपदिशसि। त्वं मां पश्यसि। सः मां वदति। सः मां वदति। सा माम् आह्वयति। शिक्षक कृपया अत्र आगच्छतु। सा छात्रा सा माम् आह्वयति। सः छात्रः सः मां पृच्छति। मां पृच्छति। वाक्यं वदन्ति वा मां प्रयोगं कृत्वा? मां त्वां। आम् अहं वदामि आचार्य। अहं हाँ, वदामि। सोनल महोदय वदतु, अनन्तरम् अनन्या महोदय। बालकः मां पृच्छति। सुन्दरं। बालकः मां पृच्छति। अनन्या महोदय। जननी माम् आह्वयति। सुन्दरं, बहु उत्तमं। मां त्वां वाक्यं कः कः वदति? अहं त्वां पश्यामि। अहं त्वां पश्यामि। त्वां पश्यामि। सुन्दरम्। इतोपि वाक्यानि फटाफट वाक्यानि। आमां वदतु। अहं वदामि। अध्यापिका मां पृच्छति। विद्यालयं गच्छति। पुनः एकवारं पूर्वाजे। छात्रः मां विद्यालयः गच्छति। मां लयं गच्छति। छात्रः मां विद्यालयं नयति। मुझे विद्यालय ले जाता है। लयति। अध्यापिका मां प्रश्नं पृच्छति। सुन्दरं, बहु उत्तमम्। अम्बरीश महोदय। त्वं मां पृच्छसि। सुन्दरं, बहु उत्तमम्। इतोपि वाक्यानि। आपणिकः मां दर्शयति। आपणिकः मां वस्तु दर्शयति। एतत् सुगन्धद्रव्यम्। एषः करदीपः। आपणिकः वस्तु दर्शयति। एषा कर्तरी। एषः दर्पणः। किम् आवश्यकं? वदतु भवान् मां वदतु किम् आवश्यकं? सुन्दरम्। इतोपि वाक्यानि। मां त्वां। वदामि आचार्य। आं मृणाल स्वागतं। त्वां मां त्वां वाक्यानि। तातः मां महाविद्यालयं नयति। तातः जनकः मां महाविद्यालयं नयति। सुन्दरं, बहु उत्तमम्। इतोपि वाक्यानि। त्वं मां प्रश्नानि पृच्छन्ति। त्वं मम प्रश्नानि पृच्छन्ति। त्वं मां पृच्छन्ति। त्वं मां प्रश्नान् पृच्छसि। सुन्दरं। सा मां कथां श्रावयति। सा अस्माकं शिक्षिका, माता, पुत्री, पितामही, दादी। सा मां कथां श्रावयति। सुन्दरं। सा गीतानि गायति। सुन्दरम्, उत्तमः प्रयत्नः। सुभाषितानि वाचयति च। सा मां सुभाषितानि वाचयति। अहं वदामि। अहं त्वां प्रश्नं पृच्छामि।
अहं त्वां प्रश्नं पृच्छामि। सुन्दरं, बहु उत्तमं। वाक्यानि। अहं त्वां कङ्कणं यच्छामि। सुन्दरं, बहु उत्तमम्। अहं त्वां कङ्कणं यच्छामि। उत्तमं, बहु सुन्दरं। कृतिका महोदय। अहं त्वां वृक्षम् आरोहामि। माम् आरोहति अथ वृक्षं। वृक्षम् अहं अहं त्वां गीतानि श्रावयामि। सुन्दरं, बहु उत्तमं। श्रावयतु कृपया। इतोपि वाक्यानि। जननी मां शाटिकां दर्शयति। सुन्दरं, बहु अहं त्वां विद्यालयम् आगच्छामि। सुन्दरं, बहु उत्तमम्। सुन्दरं, बहु मां चलभासं क्रीणाति। सुन्दरं, बहु मां स्नेहयति। सुन्दरं, बहु उत्तमम्। अध्यापकः मां पुस्तकं ददाति। सुन्दरम्। आचार्यः मां पृच्छति। पृच्छामि। आचार्यः मां प्रश्नं पृच्छति। आचार्यः मां पुस्तकं दर्शयति। त्वं मां दूरवाणीं दर्शयसि। सुन्दरम्। अहं त्वाम् उत्तरं वदामि। अहं त्वाम् उत्तरं वदामि। सुन्दरं, बहु उत्तमम्। सा भवतीं पश्यति। सुन्दरं। सा भवतीं पश्यति। सा भवन्तं पश्यति। जननी मां भोजनं ददाति। जननी मां भोजनं दर्शयति। ददाति अग्रे पठामः वयं। सुन्दरं, सुन्दरं, ज्ञानं बोधयति। सुन्दरं। औषधं ददाति। सुन्दरम्। इतोपि। अहं वदामि। आं वदतु। अहं त्वां देवालयं गच्छति। अहं त्वां देवालयं प्रेषयामि। नयामि। सुन्दरम्, उत्तमः। अहं त्वां कथां क्रीडनकं दर्शयति। सुन्दरं, बहु उत्तमम्। सुभाषितानि वाचयामि। पर्याप्तं, पर्याप्तम्। एषः वृक्षः। अहम् एतं वृक्षं पश्यामि। अहम् एतं वृक्षं पश्यामि। अहं तं वृक्षं पश्यामि। तं वृक्षम्, एतं वृक्षम्। अहम् एतं वृक्षं पश्यामि। अहम् एतं वृक्षं पश्यामि। अहम् एतौ वृक्षौ पश्यामि। अहम् एतौ वृक्षौ पश्यामि। अहम् एतान् वृक्षान् पश्यामि। अहम् एतं वृक्षं पश्यामि। अहम् एतौ अहम् एतं वृक्षं पश्यामि। अहम् एतौ वृक्षौ पश्यामि। अहम् एतान् वृक्षान् पश्यामि। अहम् एतं विदूषकं पश्यामि। अहम् एतं विदूषकं दर्शयामि। अहम् एतं विदूषकं दर्शयामि। अहं कं विदूषकं दर्शयामि? एकं विदूषकं दर्शयामि। अहं दर्शयामि प्रश्नः। उत्तरं त्वम् एतं वृक्षं दर्शयसि। त्वम् एतं विदूषकं दर्शयसि।
भवान् एतं विदूषकं दर्शयति। अहं कं विदूषकं दर्शयामि? भवान् अहम् एतं विदूषकं दर्शयसि। एतं पश्यामि। विदूषकं दर्शयसि। का उक्तवती? दर्शयति। राणी अहं राणी महोदय, अहम् एतं विदूषकं दर्शयसि। एकवारं राणी महोदय वदतु, केवलं राणी पाठक। त्वम् अहं एतं कं विदूषकं दर्शयामि? त्वम् एतं विदूषकं दर्शयसि। सुन्दरं, बहु उत्तमं, बहु उत्तमम्। अहं कं विदूषकं दर्शयामि? अनन्या महोदय। भवान् एतं विदूषकं दर्शयसि। दर्शयति। भवान् दर्शयति। सुन्दर। त्वं दर्शयसि, भवान् दर्शयति। सुन्दर। भारती महोदय, अहं कं विदूषकं दर्शयामि? भाविनी महोदय। हाँ, भाविनी महोदय, अहं कं वृक्षं दर्शयामि? चित्रा महोदय। भवान् एतं वृक्षं दर्शयति। पुनः एकवारं, पुनः एकवारं। भवान् एतं वृक्षं दर्शयति। त्वं भवान्, हाँ वदतु। त्वं एतं वृक्षं दर्शयसि। सुन्दर, उत्तम। भवान्, अहं दर्शयामि, त्वं दर्शयसि, भवान् दर्शयति। सुन्दर। धर्मेन्द्र महोदय, अहं कं करदीपं दर्शयामि? श्रीमान अम्बरीश महोदय। त्वम् एतं करदीपं दर्शयसि। दर्शयसि। पश्यसि, देखते हो। दर्शयसि, दिखाते हो। दर्शयसि। समीचीनं। त्वम् एतं करदीपं दर्शयसि। अहम् एतं करदीपं दर्शयामि। अहम् एतं करदीपं दर्शयामि। अहम् एतौ करदीपौ दर्शयामि। अहम् एतौ करदीपौ दर्शयामि। गीता सोलंकी, गीता महोदय, अहं कौ करदीपौ दर्शयामि? भवान् एतं करदीपं दर्शयति। एतं कौ करदीपौ? एतं। जाई महोदय, अहं कौ करदीपौ दर्शयामि? भवान् एतौ करदीपौ दर्शयति। हाँ, त्वम् गीता महोदय, एतौ गीता महोदय, अहं कौ करदीपौ दर्शयामि? भवान् एतौ करदीपौ दर्शयति। सुन्दरम्। एकः एतं करदीपं, द्वौ एतौ करदीपौ। अहम् एतान् करदीपान् दर्शयामि। अहम् एतान् करदीपान् दर्शयामि। अहं कान् करदीपान् दर्शयामि? भवान् एतान् करदीपान् दर्शयसि। दर्शयति। एकवारं वदामः। माइक म्यूट कुर्वन्तु सर्वे। एतम्, एषः, क्षम्यताम्, एषः, एषः, एकक्षणम्, एषः, एतौ, एते, एषः, एतौ, एते, एषः, एतम्, एषः, एतम्, एतौ,
एतौ एतान् एते एतान् एते एतान् एषः एतम् एषः एतम् एतौ एतौ एतान् एते एतान्। सर आपका वीडियो ऑफ है, दिख नहीं रहा है। हाँ हाँ अधुना अस्ति वीडियो आम् सम्यक्। एषः एतम् एषः एतम् एतौ एतौ एते एतान् एते एतान्। अहम् एतं विदूषकं पश्यामि अहम् एतौ विदूषकौ पश्यामि अहम् एतान् विदूषकान् पश्यामि। कः चित्रपतङ्गः पतङ्गः चित्रपतङ्गः चित्रपतङ्गः। अहं कं चित्रपतङ्गं पश्यामि त्वं त्वम् एतं चित्रपतङ्गं दर्शति पश्यसि पश्यसि पश्यसि। अहं कं चित्रपतङ्गं पश्यामि भवान् एतं चित्रपतङ्गं पश्यति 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 भवान् पश्यति त्वं पश्यसि अहं पश्यामि। अहम् एतं चित्रपतङ्गं पश्यामि अहम् एतं चित्रपतङ्गं पश्यामि अहम् एतौ चित्रपतङ्गौ पश्यामि। अहं कौ चित्रपतङ्गौ पश्यामि भवान् भवान् एतौ चित्रपतङ्गौ पश्यति पश्यति अथवा दर्शयति दर्शयति अहं पश्यति अहं पश्यामि अहं दर्शयामि अहं पश्यामि अहं दर्शयामि भेदः अस्ति। अस्तु अहम् एतं चित्रपतङ्गं पश्यामि अहम् एतं चित्रपतङ्गं पश्यामि अहम् एतं चित्रपतङ्गं पश्यामि अहम् एतान् चित्रपतङ्गान् पश्यामि। अहं कान् चित्रपतङ्गान् पश्यामि भवान् एतान् चित्रपतङ्गान् पश्यति भवान् पश्यति। सुन्दरम्। मशकः पुष्पमहोदय भवती कं मशकं पश्यति पुष्पमहोदय आम् मधुमक्खी नहीं न भवती कं मशकं पश्यति न आचार्य न पश्यति। अस्तु जाई महोदय भवती कं मशकं पश्यति अहम् एतं मशकं पश्यामि। मारिया महोदय भवती कं मशकं पश्यति अहं अहं तं
मशकः पश्यति पश्यामि अहं तं मशकं पश्यामि। मीता महोदय भवती कं मशकं पश्यति? अहम् एतं मशकं पश्यामि। मिली महोदय भवती कं मशकं पश्यति? अहं तं मशकं पश्यामि। भवती एतं पश्यामि। भवती पश्यामि। पश्यति। सुंदर। अहम् एतं मशकं पश्यामि। अहम् एतं मशकं पश्यामि। अहम् एतौ मशकं पश्यामि। अहं कौ मशकौ पश्यामि? भवान् एतौ मशकौ पश्यति। अहं पश्यामि। अहं पश्यामि। भवान् एतान् मशकान् पश्यति। सुंदर। भवान् एतान् मशकान् पश्यति। समीचीनं सुन्दरम्। एकवारं वदामः एतम् एतं एतं एतौ एतान् एतान् तान् एतम् एतौ एतान् एतान् सुन्दर। अहं वस्तु दर्शयामि। वाक्यं वदतु मृणाल। पुल्लिङ्गं चषकः। अहं चषकेन जलं पिबति। अधुना वाक्यं किं वदामि? अस्तु। अच्छा। हाँ राणी महोदय वदति वाक्यम्। अहम् एतं चषकं पश्यामि। राणी महोदय वदति एकवारं पुनः। अहम् एतं चषकं पश्यामि। अहम् एतं चषकौ पश्यामि। एकवारं ध्यानपूर्वकम्। अहम् एतौ चषकं पश्यामि। पुनः ध्यानपूर्वक। अन्य मध्यमा वदन्तु। अन्यमा वदन्तु। राणी महोदय पुनः ध्यानपूर्वकम्। अहम् एतौ चषकौ पश्यामि। सुन्दरम्। अहम् एतान् चषकान् पश्यामि। नेहाल महोदयः। आम् आचार्य। अहम् एतं सुधाखण्डं पश्यामि। अहम् एतौ सुधाखण्डौ पश्यामि। सुन्दरम्। अहम् एतौ सुधाखण्डौ पश्यामि। सर वीडियो नहीं है आपका। नेहा महोदय नेहाल महोदय वीडियो नास्ति वा? अस्ति। वदतु वा। अहम् एतान् सुधाखण्डः पश्यामि। सुन्दरम्। अहम् एतान् सुधाखण्डान् पश्यामि। राधा महोदय प्रयत्नं करोति? आम् आचार्य। वदतु। अहम् एतं दन्तपुच्छं पश्यामि। सुन्दरं बहु उत्तमम्। अहम् एतं दन्तकूर्चं पश्यामि। राधा महोदय। अहम् एतौ दन्तपुच्छौ पश्यामि। सुन्दरं बहु उत्तमम्। अहम् एतान् दन्तकूर्चान् पश्यामि। अहम् एतं दन्तकूर्चं पश्यामि। अहम् एतौ दन्तकूर्चौ पश्यामि।
अहम एतान दंतकूर्चान पश्यामि। सुंदरम। मारिया महोदय। आम् आचार्य। एक क्षणम्। वदतु वाक्यम्। चमसः। ओके। अहम् एतं चमसः पश्यामि। अहम् एतौ चमसौ पश्यामि। अहम् एतान् चमसान् पश्यामि। एक वचने पुनः वाक्यम्। अहम् एतं चमसः पश्यामि। अहम् एतौ एक वचने एतं चमस चमसं पश्यामि। अहम् एतौ चमसौ पश्यामि। अहम् एतान् चमसान् पश्यामि। सुंदरम, बहु उत्तम। संजय महोदय। धन्यवाद आचार्य। स्वागतम्। अहम एतं पिञ्जं पश्यामि। अहम एतौ पञ्जौ पश्यामि। पुनः एकवारं सम्यक् पठतु। नाम किमस्ति? पिञ्जौ। अहम एतौ पिञ्जौ पश्यामि। अहम एतान् पिञ्जान् पश्यामि। अहम एतान् पिञ्जान् पश्यामि। एतम् एतौ एतान्। समीचीनम्। कः वदति वाक्यं? दूरे। अहं वदामि। अनन्या महोदय। सर मुझे वो पहले शब्द नहीं समझ। हाँ, कंस। तम कंसम पश्यामि। पीछे से आवाज आ रही है। अनन्या महोदय, बच्चा बोल रहा है क्या पीछे? हाँ, पूर्वा महोदय, तावत् पर्यन्तं भवती वदतु। कंसः। एतं कंसं एतं दूरे। सः तम कंसम। हाँ, अनन्या महोदय वदतु। अस्तु। तम कंसं पश्यसि। अहं वदामि। चित्रा महोदय। अहं तं कंसं पश्यामि। अहं तौ कंसौ पश्यामि। अहं तान् कंसान् पश्यामि। सुंदरम। रक्षन्दा महोदय। अहं तं दर्पणं पश्यामि। अहं तौ दर्पणौ पश्यामि। अहं तान् दर्पणान् पश्यामि। कोकिला महोदय। अहं तं हस्तं पश्यामि। अहं तौ हस्तौ पश्यामि। अहं तान् हस्तान् पश्यामि। सुंदरम। तम तौ तान्। एतम एतौ एतान्। अर्थः सर्वेषां स्पष्टः वा? इदानीं कष्टं तु न? स्पष्टम्। बाकी आप जितनी प्रैक्टिस करेंगे उतना आएगा। प्रयत्नं कुर्वन्तु। वाक्य निर्माणम् अधिकाधिकं कुर्वन्तु। अत्र अहम् उदाहरणानि दर्शयामि। ये चषकः, चमसः, कंसः जो है वो उदाहरण है, एग्जाम्पल्स हैं। लेकिन बाकी आपको और नए शब्द या जो शब्द आपने सीखे हैं उन शब्दों को लेकर के बालकः, शिक्षकः, युवकः, न्यायाधीशः, चालकः, पाचकः, कृषकः, इन शब्दों को लेकर के वाक्य आप बोलिए और बनाइए। समीचीन। एक क्षणम्। अहं विद्युत् ज्वालयामि।
अत्र अंधकारः भवति विद्युत् ज्वालयामि। त्वं जलं पिबसि हाँ, आम् अहं जलं पिबामि। सत्यम्। त्वं विद्युतं ज्वालयसि। आम् सत्यम् अहं विद्युतं ज्वालयामि। त्वं जलं पिबसि। सुन्दरम्। हम तत् जलं पिबति। ओ भवान् तत् जलं पिबति। समीचीनम्। हाँ। अय्यो। एषा द्विचक्रिका। अहम् एषा द्विचक्रिका पश्यामि। अहम् एषा द्विचक्रिका पश्यामि। हाँ, वाक्यं शुद्धं करोतु। कः करोति? अहम् एतां द्विचक्रिकां पश्यति। अहम् एतां द्विचक्रिकां भवान् अम्बरीश महोदय। द्विचक्रिकां पश्यति। अम्बरीश महोदय वदतु। त्वम् एतां द्विचक्रिकां पश्यसि। सुन्दरं, बहु उत्तमम्। अम्बरीश महोदय। त्वं तां द्विचक्रिके पश्यसि। पुनः एकवारं। त्वं तौ एते त्वम् एते द्विचक्रिके पश्यसि। सुन्दरं, बहु उत्तमम्। त्वं तां त्वं एतां तौ एतां ते ताः एतां त्वं एता त्वम् एता द्विचक्रिकां पश्यसि। सोनल महोदय, सोनल दीक्षित भवती प्रयत्नं करोति? आम् आचार्य। त्वं एतां द्विचक्रिकां पश्यसि। त्वं एते द्विचक्रिके पश्यसि। त्वं एताः द्विचक्रिकाः पश्यसि। द्विचक्रिकान् त्वम् एताः एताम् एते एताः हाँ, अन्यः कः प्रयत्नं करोति? कृतिका महोदय। जी अहम् एताम् अग्निपेटिकां पश्यामि। अहम् एते अग्निपेटिके पश्यामि। अहम् एताः अग्निपेटिकाः पश्यामि। सुन्दरं, बहु उत्तमम्। इतोपि कः प्रयत्नं करोति? अहं वदामि।
आम् अहं वदामि सर्। वदामि। धर्मेन्द्र महोदय, स्वागतम्। धर्मेन्द्र महोदय। आम्। अहम् एतां मालां पश्यामि। अहम् एते माले पश्यामि। सुन्दरम्। अहम् एतान् एताः मालां पश्यामि। सुन्दरं, बहु उत्तमम्। अहम् एतां मालाम्, एते माले, एताः मालाः। तां मालां, ते माले, ताः मालाः। सुन्दरं, बहु उत्तमम्। अस्तु। मां, त्वं मां पश्यसि, अहं त्वां पश्यामि, अहं त्वां पश्यामि। धर्मेन्द्र महोदय, अहं त्वां पश्यामि। अम्बरीश महोदय, अहं त्वां पश्यामि। अहं त्वां, अहं युवां पश्यामि। अनन्या महोदया, सोनल महोदया, अहं युवां पश्यामि। पुष्प महोदया, मंजुला महोदया, अहं युवां पृच्छामि, अहं युवां पृच्छामि। पूर्वा महोदया, अनिता महोदया, अहं युवां वदामि। भारती महोदया, गीता महोदया, अहं युवां आह्वयामि, अहं युवां आह्वयामि। मारिया महोदया, केतन महोदय, अहं युवां वदामि, पृच्छामि, दर्शयामि, उपदिशामि, आदिशामि। उपदिशामि, उपदेश देता हूं। आदिशामि, आदेश करता हूं। अहं त्वाम आदिशामि, अहं युवाम आदिशामि। अहं त्वाम मृणाल। अहं त्वां पृच्छामि, नेहा महोदया, अहं त्वां पृच्छामि। निरवि महोदया, अहं त्वां पृच्छामि। अहं युष्मान् पृच्छामि, त्वां युवां युष्मान्। एकवारं वदन्ति मया सह। माइक म्यूट कृत्वा, माइक म्यूट रखिए। त्वां युवां युष्मान्, त्वां युवां युष्मान्, त्वां युवां युष्मान्। मां आवां अस्मान्, मां आवां अस्मान्। अस्माकं अध्यापिका रमा, सा अस्मान् संस्कृतं पाठयति। अस्माकं गणिताध्यापकः उत्तमः, सः अस्मान् विनोदकणिकाः श्रावयति। विनोदकणिकाः उक्त्वा अस्मान् सर्वान् हासयति। माम् आवाम् अस्मान्, त्वां युवां युष्मान्। स्पष्टम? सभी को समझ में आया? वदन्तु एकवारं। यदि वदन्ति तर्हि अभ्यासः भवति। माइक ऑन कुर्वन्तु, चिन्ता नास्ति। किञ्चित् कोलाहलः भवति। मां अस्माकं नास्ति। पुनः एकवारं। मां
स्पष्टम्? आम् आचार्य। भवन्तं भवन्तं भवन्तौ ध्यानपूर्वकं बहुवचनं भवतः भवन्तः न भवतः भवन्तं एकवारं शृण्वन्तु सर्वे। अहं पुनः वदामि, मध्यमा वदन्तु। भवन्तं भवन्तौ न भवन्तं भवन्तौ, बहुवचने भवतः भवन्तं भवन्तौ भवतः। सम्यक् वदन्तु। भवन्तं सुन्दरं, पर्याप्तम्। अम्बरीश महोदय, अहं भवन्तं पृच्छामि। अम्बरीश महोदय। धर्मेन्द्र महोदय, अहं भवन्तौ पृच्छामि। अम्बरीश महोदय, धर्मेन्द्र महोदय, केतन महोदय, अहं भवतः पृच्छामि। भवतः, त्वां त्वां त्वां, युष्मान्, भवन्तं भवन्तं भवन्तं, भवतः, अहं भवतः पृच्छामि। हाँ, प्रवीणा महोदया, अहं भवतीं पृच्छामि। राधा महोदया, अहं भवतीं पृच्छामि। अहं भवत्यौ पृच्छामि। अहं भवतीं पृच्छामि। अहं भवत्यौ पृच्छामि। राधा महोदया, रक्षन्दा महोदया, रानी महोदया, अहं भवतीः भवतः भवतीः, अहं भवतीः पृच्छामि। सोनल महोदया, सुमति महोदया, विद्या महोदया, अहं भवतीः पृच्छामि। अहं काः पृच्छामि? अहं भवतीः पृच्छामि। त्वं भवतीः पृच्छति। सुन्दरम्। वाक्यं वक्तुं शक्नुवन्ति? भवन्तं भवन्तौ भवतः भवतीं भवत्यौ भवतीः। कः वदति वाक्यम्? एकमेकं वाक्यं, शुद्धं वाक्यं। मारिया महोदय वदतु। त्वं भवतीं पृच्छसि। त्वं भवत्यो पृच्छसि। त्वं भवतीः पृच्छसि। अहं भवन्तं पृच्छामि। अहं भवन्तौ पृच्छामि। अहं भवन्तः पृच्छामि। भवतः बहुवचनं। भवतः बहुवचनं भवतः। अहं भवतः पृच्छामि। वो स्त्रीलिंग पुल्लिंग है? पुल्लिंग है। अच्छा, भवतः पृच्छामि। स्त्रीलिंगे अहं भवतीः पृच्छामि, पुल्लिंगे अहं भवतः पृच्छामि। आप सबको, भवतः आप सबको पृच्छामि। स्पष्टं वाक्यपर्यन्तं सर्वेषां स्पष्टम्? आम् आचार्य। अन्यः कः वदति वाक्यानि? त्वं भवतः गायसि गायति। क्या मतलब इसका? क्या मतलब? ना त्वं भवन्तं पृच्छामि। एवं भवन्तौ पृच्छामि। एवं भवतः पृच्छामि। अहं भवन्तौ पृच्छामि। अहं भवतः पृच्छामि। अहं भवती पृच्छामि। एवं भवत्यौ पृच्छामः। भवती पृच्छामि। सुन्दरम्। अहं भवतः पश्यामि। अहं भवन्तं पश्यामि। सुन्दरं। द्विवचनं।
द्विवचनम अहं भवन्त्यौ पश्यामि भवन्तौ भवन्तौ पश्यामि बहुवचनम अहं भवतः पश्यामि सुंदरम अहं भवन्तं पश्यामि उत्तमम् स्त्रीलिंगे अहं भवन्तीं पश्यामि भवतीं पश्यामि अहं भवन्त्यौ पश्यामि अहं भवत्यौ पश्यामि अहं भवतीः पश्यामि सुंदर बहुत उत्तम अहम भवतीः पश्यामि मैं आप सबको देखती हूँ समीचीनम् अहं भवन्तम् आह्वयामि अहं भवन्तौ आह्वयामि अहं भवतः आह्वयामि रामः भवतीम् आह्वयसि रामः भवत्यौ आह्वयसि रामः भवतीम् आह्वयसि रामः आह्वयति त्वम् आह्वयसि मैं प्रयत्न कर सकती हूँ। हाँ करो तो स्वागत एतां भवतीं गायति एतां भवतीं गायति भवतीं का क्या मतलब कोई लड़की कोई स्त्री गाती है भवती गायति भवतीं मतलब आपको एताम भवती आप इसको आपको गाती हूँ हाँ हाँ क्या गाती हाँ भूल है मेरी नहीं भूल की बात नहीं है भवंतम आपको भवतीम आपको को अर्थ है हाँ भवतीम पृच्छामि आपको पूछती हूँ भवतीम वदामि आपको बोलती हूँ भवतीम पश्यामि आपको देखती हूँ किंतु भवतीम गायति नहीं होगा मैं आपको गाती हूँ नहीं पूछती हूँ बोलती हूँ बताती हूँ देखती हूँ ये तत् संभव पुनः एक बार प्रयत्न करो तो बाद में प्रयत्न करते हैं। अस्तु अहं वदामि हाँ वदतु जनकः भवन्तं पृच्छति जनकः भवन्तौ पृच्छति जनकः भवतः पृच्छति जनकः भवतीं पृच्छति जनकः भवत्यौ पृच्छति जनकः भवतीः पृच्छति सुंदर बहुत अहं वदामि आचार्य संजय महोदय आम् आचार्य शिक्षकः भवन्तः पृच्छति शिक्षकः भवन्तौ पृच्छति शिक्षकः भवतः पृच्छति एक वचनं पुनः वदतु शिक्षकः भवन्तः पृच्छति पुनः एकवारं ध्यानपूर्वकं शिक्षकः भवन्तं पृच्छति शिक्षकः भवन्तौ पृच्छति शिक्षकः भवतः पृच्छति आरक्षकः भवतीं पृच्छति आरक्षकः भवत्यौ पृच्छति आरक्षकः भवतीः पृच्छति सुन्दरम् उत्तमं पर्याप्तम् अत्र पर्यन्तं स्थापयामः गतदिवसे वयं सुभाषितानि पठितवन्तः सुभाषितानि स्मरणम् अस्ति एकं सुभाषितं द्वे सुभाषिते त्रीणि तत् सुभाषितं ते सुभाषिते तानि सुभाषितानि भवान् तत् सुभाषितं वदतु भवान् ते सुभाषिते वदतु भवान् तानि सुभाषितानि वदतु तानि सुभाषितानि कः वदति स्मरणम् अस्ति वा किं किं सुभाषितम् अस्ति द्वितीया विभक्त्याः सुभाषितम् वसुदेव सुतं देव हाँ वदतु कृतिका महोदय स्मरति वा कौन सा बोलना है कोई सा भी बोलो एनीवन कल पढ़े थे 3 उनमें से पहला सुभाषित प्रथमम सुभाषितम कल का मुझे याद नहीं है हाँ अरे किसको पता है गीता महोदय नंबर क्या है वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं
सुन्दरं बहु उत्तमम्। एतत् सुभाषितं कः वदति, अन्यः कः वदति? अहं वदामि। आचार्य पृष्ठ संख्या 850 अधिकं 400। कः वदति? नाम पुनः एकवारं। मीता। हाँ, गीता महोदया उक्तवती। मीता महोदया वदतु। रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयने यः स्मरेन् नित्यं दुःस्वप्नस्तस्य नश्यति। सुन्दरं बहु उत्तमं। कः वदति? अन्यः वदामि आचार्य। वदतु। स्वागतम्। ये बुक में से है? आमां पुस्तके अस्ति। पृष्ठ संख्या 850। वसुदेव सुतं देवं कंसं चाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। वसुदेवसुतं देवं वसुदेवसुतं देवं कंसचाणूरमर्दनं कंसचाणूरमर्दनं देवकी परमानंदम कृष्णं वंदे जगद्गुरुं। पुनः एक बार मारिया महोदय। वसुदेवं सुतं देवं कंस। मारिया महोदय। वसुदेवसुतं देवं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। सुंदर उत्तम प्रयत्न। अन्य अहं वदामि आचार्य। सोनल महोदया वदतु। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं श्रीजानकीनायकं रामचन्द्रं भजे। पुष्पा महोदया वदतु। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं श्रीरामचन्द्रं भजे। मंजुला महोदया अस्ति वा? मंजुला महोदया वदति। प्रवीणा महोदया वदति। आचार्य। विनोद महोदया वदतु। स्वागतम्। वसुदेव सुतं देवं कंसचारूणमर्दनं वासुकी देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। सुन्दरं बहु उत्तमम्। अहं वदामि महोदय। हाँ वदतु। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। सुन्दरं बहु उत्तमम्। अन्यः कः प्रयत्नं करोति? मंजुला महोदय। प्रवीणा महोदय वदतु। ऊर्ध्वमूलाधः शाखम् अस्वस्थं प्राहुर्व्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेद्वितः। पर्याप्तं बहु उत्तमम्। अत्र अस्माकं पाठ्यक्रमे अस्ति ततः वदतु। 458 पेज। कौन सा पेज नंबर, कौन सा बुक? सुनिए वाक्य व्यवहार पुस्तकम 458 पेज। हाँ। हम वदामि। मीना रावल मीना महोदया वदतु। आचार्य।
वसुदेवसुतं देवं कंसचारुणमर्दनं देवकी परमानन्दनं कृष्णं वन्दे जगद्गुरुम्। देवकी परमानंदम और पूर्वम अस्ति कंस चाणूर चाणूर चारुणन मर्दनं चाणूर कंस चारुणमर्दनं चाणूर कंस चाणूरमर्दनं। सुंदर। अहं वदामि वा? वदामि वा महोदय? अहं वदामि महोदय। मृणालः वदतु। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। सुंदर। अनिता महोदय, अनिता सेलारिया। रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयने यः स्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। सुंदर, बहुत। हम वदामि आचार्य? कृतिका महोदय। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। सुंदर, बहुत उत्तम। हम वदामि? अनन्या महोदय। अच्युतं केशवं रामनारायणं कृष्णदामोदर वासुदेवं हरि श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। कोकिला महोदय, स्वागत। रामं स्कन्दं हनुमन्तं वैनतेयं मृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। सुंदर, उत्तम, बहुत। अन्यः कः वदति? वदामि वा महोदय? रक्षन्दा महोदय, त्रीणि अपि सुभाषितानि वदति वा? त्रीणि पेज नंबर 400। वदामि आचार्य। 400। हाँ, सुनिए सुनिए चिन्मय महोदय, सुनिए चित्रा महोदय। 458 मुझे 481 बॉक्स पश्यतु। वदामि वा महोदय? हाँ, वदतु रक्षन्दा महोदय। वाक्य व्यवहार बुक है ना? वाक्य व्यवहार बुक। हाँ, वाक्य व्यवहार बुक में 458 पेज में। सर मैं बोलूं? रक्षन्दा महोदया वदतु। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। रामम स्कंदम बीच वाला। रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयने यस्मरे नित्यं दुःस्वप्नस्तस्य नश्यति। प्रवीणा महोदय। हाँ सर। रामाय रामभद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। प्रवीणा महोदय, पृष्ठ संख्या 458 458। ओके। अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। सुंदर, बहुत उत्तम।
उत्तमं सर्वे अपि उत्तमं प्रयत्नं कृतवन्तः। इतोपि सम्यक् रूपेण सर्वेपि अभ्यासं कुर्वन्तु। एतानि त्रीणि अपि सुभाषितानि कण्ठस्थीकुर्वन्तु। अत्र द्वितीया विभक्त्याः किं किं पदम् अस्ति, द्वितीया विभक्त्याः पदम् अस्ति, किं पदम् अस्ति तस्य परिचयं कुर्वन्तु। अर्थमपि अवगन्तुं प्रयत्नं कुर्वन्तु। पुस्तके अर्थः लिखितः अस्ति। एकवारं वयं तम् अर्थं पठामः, पुनः अग्रे कक्षायाम् अर्थविषये चर्चां कुर्मः। अद्य अत्रैव वयं वर्गं सम्पन्नं कुर्मः। बीच में आप लोगों का माइक कभी कभी बहुत डिस्टर्ब करता है। थोड़ा सा आप माइक को चेक कीजिए। आपके पास में या बैक साइड में पंखा, जहां पर माइक पे सीधी हवा लगती है, तब भी शोर बहुत होता है। तो यदि पंखा आप चलाते हैं तो माइक पे सीधा उसका प्रेशर ना आए, ऐसा प्रयत्न कीजिए। वर्ग में व्यवधान ना हो, डिस्टर्ब ना हो, ये हमारा कर्तव्य है। कभी कभी वो माइक का डिस्टर्बेंस हमें नहीं आता, लेकिन हमें छोड़कर बाकी सबको परेशान करता है। तो इसलिए थोड़ा सा उसके ऊपर भी ध्यान दीजिए। ठीक है, तो यहीं तक रखते हैं। श्लोक के नीचे अर्थ दिया हुआ है, एक बार आप सरल शब्दों में दिए हुए उस अर्थ को पढ़िए और वहां पर जो दिया हुआ है, सप्तवादने अपि वर्ग अस्ति पुनः जॉइन कुर्मः वयं। शांति मंत्रम वदामः। सर जरा थोड़ा और अर्थ चाहिए, बाद में कल भी बता सकते हैं। थोड़े वर्ड्स मुझे समझते नहीं और बैकग्राउंड भी मालूम नहीं पड़ता उसका, इसलिए। हाँ ठीक है, जो समझ में नहीं आया आप पूछिएगा, बताऊंगा मैं वर्ग में। कल के वर्ग में चर्चा 7 बजे का भी वर्ग है, आप उसको भी ज्वाइन कर सकते हैं। ठीक है। अभी शांति मंत्रम वदामः वयम सर्वे म्यूट कुर्मः। हम सब म्यूट करेंगे माइक को। प्रथमां पंक्तिं केवलम अहम वदामि। प्रथमां पंक्तिं केवलम अहम वदामि। द्वितीय पंक्तिं वयं सर्वे मिलित्वा प्रथम पंक्तितः अनन्तरं वदामः। ओम सर्वे भवन्तु सुखिनः। ओम सर्वे भवन्तु सुखिनः। सर्वे सन्तु निरामयाः। सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। सभी को सादर नमस्कार। नमो नमः आचार्य। धन्यवाद महोदय। नमो नमः आचार्य। नमो नमः आचार्य। नमो नमः महोदय, नमो नमः आचार्य। धन्यवाद। पुनर्मिलामः।